श्री श्रीसत्यनारायण अष्टोत्तरशतनामावलि ॐ नारायणाय नमः ॐ नराय नमः ॐ शौरये नमः ॐ चक्रपाणये नमः ॐ जनार्दनाय नमः ॐ वासुदेवाय नमः ॐ जगद्योनये नमः ॐ वामनाय नमः ॐ ज्ञानपञ्जराय नमः ॐ श्रीवल्लभाय नमः ॐ जगन्नाथाय नमः ॐ चतुर्मूर्तये नमः ॐ व्योमकेशाय नमः ॐ ृषकेशाय नमः ॐ शङ्कराय नमः ॐ गरुडध्वजाय नमः ॐ नारसिंहाय नमः ॐ महादेवाय नमः ॐ स्वयंभुवे नमः ॐ भुवनेश्वराय नमः ॐ श्रीधराय नमः ॐ देवकीपुत्राय नमः ॐ पार्थसारथये नमः ॐ अच्युताय नमः ॐ शङ्कपाणये नमः ॐ परं ज्योतिषे नमः ॐ आत्मज्योतिषे नमः ॐ अचञ्चलाय नमः ॐ श्रीवत्साङ्काय नमः ॐ अखिलाधाराय नमः ॐ सर्वलोकप्रतिप्रभवे नमः ॐ त्रिविक्रमाय नमः ॐ त्रिकालज्ञानाय नमः ॐ त्रिदाम्ने नमः ॐ करुणाकराय नमः ॐ सर्वज्ञाय नमः ॐ सर्वगाय नमः ॐ सर्वस्मै नमः ॐ सर्वेशाय नमः ॐ सर्वसाक्षिकाय नमः ॐ हरये नमः ॐ शारङ्गिणे नमः ॐ हराय नमः ॐ शेषाय नमः ॐ हलायुधाय नमः ॐ सहस्रबाहवे नमः ॐ अव्यक्ताय नमः ॐ सहस्राक्षाय नमः अक्षराय नमः ॐ क्षराय नमः ॐ गजारिज्ञाय नमः ॐ केशवाय नमः ॐ केशिमर्दनाय नमः ॐ कैटभारये नमः ॐ अविद्यारये नमः कामदाय नमः ॐ कमलेक्षणाय नमः ॐ हंसशत्रवे नमः ॐ अधर्मशत्रवे नमः ॐ काकुत्साय नमः ॐ कगवाहनाय नमः ॐ नीलाम्बुदद्युतये नमः ॐ नित्याय नमः ॐ नित्यतृप्ताय नमः ॐ नित्यानन्दाय नमः ॐ सुराध्यक्षाय नमः ॐ निर्विकल्पाय नमः ॐ निरञ्जनाय नमः ॐ ्रह्मण्याय नमः ॐ पृथिवीनाथाय नमः ॐ पीतवासये नमः ॐ गुहाश्रयाय नमः ॐ वेदगर्भाय नमः ॐ विभवे नमः ॐ विष्णवे नमः श्रीमते नमः ॐ त्रैलोक्यभूषणाय नमः ॐ यज्ञमूर्तये नमः ॐ अमेयात्मये नमः ॐ वरदाय नमः ॐ वासवानुजाय नमः जितेन्द्रियाय नमः ॐ जितक्रोधाय नमः ॐ समुद्दृष्टये नमः ॐ सनातनाय नमः ॐ भक्तप्रियाय नमः ॐ जगत्पूज्याय नमः ॐ परमात्मने नमः ॐ असुरान्तकाय नमः ॐ सर्वलोकानामन्तकाय नमः ॐ अनन्ताय नमः ॐ अनन्तविक्रमाय नमः ॐ मायाधाराय नमः ॐ निराधाराय नमः सर्वाधाराय नमः ॐ धराधाराय नमः ॐ निष्कलङ्काय नमः ॐ निराभासाय नमः ॐ निष्प्रपञ्चाय नमः ॐ निरामायाय नमः ॐ भक्तवश्याय नमः महोधाराय नमः ॐ पुण्यकीर्तये नमः ॐ पुरातनाय नमः ॐ त्रिकालज्ञाय नमः ॐ विष्टरश्रवसे नमः ॐ चतुर्भुजाय नमः श्रीसत्यनारायणस्वामिने नमः इति श्रीसत्यनारायणस्वामी अष्टोत्तरसमाप्तः